प्रिय भक्तों, आज हम आपके लिए 10 महाविद्याओं में दूसरी देवी माँ तारा की कथा, उनकी महिमा और उनका एक दिव्य स्तोत्र लेकर आए हैं। करुणा, ज्ञान और मुक्तिदायिनी शक्ति का स्वरूप, जिन्हें नील सरस्वती भी कहा जाता है, वे भयावह रूप में भी कल्याणकारी हैं और अपने भक्तों को जीवन के महासागर से पार लगाने वाली तारिणी देवी हैं। कथा है कि जब समुद्र मंथन हुआ तो हलाहल विष ने संपूर्ण सृष्टि को संकट में डाल दिया। उस समय भगवान शिव ने उस विष को पी लिया और सभी को भय से मुक्त किया, लेकिन उनके कंठ में ज्वाला और वेदना फैल गई। तब देवी तारा प्रकट हुई। उन्होंने भगवान शिव को शिशु के समान बनाकर अपनी गोदी में ले लिया। अपने स्तनों का अमृत पिलाकर उनके विष की ज्वाला को शांत किया। इसीलिए तारा को जीवन रक्षक और अमृतदायिनी भी कहा जाता है। शास्त्रों में वर्णन है कि तारांबा हृदय स्तोत्र का पाठ करने वाला साधक कभी भी भय, शत्रु या मृत्यु से विचलित नहीं हो पाता। यह स्तोत्र साधक को अकाल मृत्यु से बचाता है, वाणी में दिव्यता प्रदान करता है और आत्मा को मोक्ष के मार्ग की ओर ले जाता है। कहा गया है, जो साधक इस स्तोत्र का नियमित जप करे, उसकी जिह्वा से निकला हर शब्द सच्चा और प्रभावकारी हो जाता है। उसकी वाणी से ही शत्रु परास्त हो जाते हैं और मित्र आकर्षित होते हैं। माँ तारा से जुड़ा एक रहस्य यह भी है कि वे महाशून्य की अधिष्ठात्री देवी हैं। साधक जब गहन ध्यान में जाता है तो उसे शब्दों और विचारों से परे का मौन प्राप्त होता है। वही मौन माँ तारा का सच्चा वरदान है। कहा गया है कि ब्रह्मांड के आरंभ में जो प्रथम ध्वनि गूंजी, ओम, उसी ध्वनि की अधिष्ठात्री माँ तारा हैं। इसीलिए वे वाणी की देवी और सर्वोच्च ज्ञान की जननी भी कहलाती हैं। जो भक्त श्रद्धा पूर्वक माँ तारा का स्मरण करे, उसके जीवन से अज्ञान, भय और शत्रु हमेशा के लिए मिट जाते हैं। वह सत्य, ज्ञान और अमृत की ओर अग्रसर हो जाता है। माँ तारा जो हर संकट से पार लगाती हैं, आज भी अपने भक्तों को तारण करती हैं। इसीलिए उन्हें देवी तारा कहा जाता है। तो चलिए, अब हम अपने दृश्य अदृश्य सभी शत्रु, भय, संकटों के नाश के लिए माँ तारा से प्रार्थना करें और उनके इस दिव्य स्तोत्र का जाप आरंभ करते हैं। ओम श्री गणेशाय नमः। श्री तारांबा हृदयम्। श्री शिवुवाच। शृणु पार्वती भद्रं ते लोकानां हितकारकं कथ्यते सर्वदा गोप्यं ताराहृदयमुत्तमम्। श्री पार्वत्युवाच। स्तोत्रं कथं समुत्पन्नं कृतं केन पुरा प्रभो कथ्यतां सर्ववृतान्तं कृपां कृत्वा ममोपरि। श्रीशिवुवाच। रणे देवासुरे पूर्वं कृतमिन्द्रेण सुप्रिये दुष्टशत्रुविनाशार्थं बलवृद्धि यशस्करम्। ॐ अस्य श्रीमद् उग्रतारा हृदय स्तोत्र मन्त्रस्य श्रीभैरव ऋषिः, अनुष्टुप् छन्दः, श्रीमदुग्रतारा देवता, स्त्रीं बीजम्, ॐ शक्तिः, नमः किल्कं, सकल शत्रु विनाशार्थे जपे विनियोगः। करन्यासः। ॐ स्त्रीं अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ हुं मध्यमाभ्यां नमः। ॐ त्रीं अनामिकाभ्यां नमः। ॐ ऐं कनिष्ठिकाभ्यां नमः। ॐ हंसः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ स्त्रीं हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ हुं शिखायै वषट्। ॐ त्रीं कवचाय हुं। ॐ ऐं नेत्रत्रयाय वौषट्। ॐ हंसः अस्त्राय फट्। अथ ध्यानम्। ध्यायेत कोटि दिवाकर धुति निभां बालेन्दुयुक्शेखरां रक्ताङ्गीं विकटां सुरक्तवसनां पूर्णेन्दुबिम्बाननां पाशङ्कगं महाङ्कुशादि ददतीं दोर्भिश्चतुर्भिर्युतां नानाभूषणभूषितां भगवतीं तारां जगतारिणीम्। एवं ध्यायत्वा शुभां तारां ततस्तु हृदयं पठेत्। तारिणी तत्त्वनिष्ठानां सर्वतत्त्वे प्रकाशिका। रामा भिन्ना पदा शक्ति शत्रुनाशं करोतु मे। सर्वदा शत्रुसंरम्भे तारा मे कुरुतां जयम्। स्त्रीं त्रीं सर्वरूपिणी देवी त्रिषु लोकेषु विश्रुता। तव स्नेहानं यख्यातं न पशूनां प्रकाशयेत्। शृणु देवी तव स्नेहा तारा नामानि तत्त्वतः। वर्णयिष्यामि गुप्तानि दुर्लभानि जगत्त्रये। तारिणी तरला तारा त्रिपुरा तरणी प्रभा। तत्त्वरूपा महासाध्वी सर्वसज्जन पालिका। रमणीया रजोरूपा जगत्सृष्टि करि परा। तमोरूपा महामाया घोररावा भयानका। कालरूपा कालिकाख्या जगद्विध्वंसकारिणी। तत्त्वज्ञाना परानन्ता तत्त्वज्ञान प्रदानघा। रक्ताङ्गी रक्तवस्त्रा च रक्तमाला सुशोभिता। सिद्धिलक्ष्मीश्च ब्रह्माणि महाकाली महालया। नामान्यतानि ये मृत्यास सर्वदैकाग्रमानसः। प्रपठन्ति प्रिये तेषां किङ्करत्वं करोम्यहम्। तारां तार परां देवीं तारकेश्वर पूजितां। तारिणीं भावपाथोधे रुग्रतारां भजाम्यहम्। स्त्रीं ह्रीं हुं त्रीं फणमन्त्रेण जलं जपत्वाभिषेचयेत्। सर्वरोगाः प्रणश्यन्ति सत्यं सत्यं वदाम्यहम्। त्रीं स्वाहान तैर्महामन्त्रैश्चन्दनं साधयेत्। ततः तिलकं कुरुते प्राज्ञो लोको वश्यो भवेत् प्रिये। स्त्रीं ह्रीं त्रीं स्वाहा मन्त्रेण शमशानं भस्म मन्त्रयेत्। शत्रोर्ग्रह प्रतिक्षिप्ते शत्रोर्मृत्युर्भविष्यति। ह्रीं हुं स्त्रीं फडन्त मन्त्रैः पुष्पं संशोध सप्तधा। उच्चाटनं करोत यासु रिपूणां नैव संशयः। स्त्रीं त्रीं ह्रीं मन्त्रवर्येण अक्षताश्चाभिमन्त्रितः। तत्प्रतिक्षेपमात्रेण शीघ्रमायाति मानिनी। हंसः ॐ ह्रीं स्त्रीं हुं हंसः इति मन्त्रेण जप्तेन शोधितं कज्जलं प्रिये। तस्य वै तिलकं कृत्वा जगन्मोहं सैवसं नयेत्। ताराया हृदयं देवी सर्वपापप्रणाशनं। राजपेयादियज्ञानां कोटिकोटि गुणोत्तरम्। गंगादि सर्वतीर्थानां फलं कोटि गुणं स्मृतम्। महादुःखे महारोगे संकटे प्राणसंशये। महाभये महाघोरे पठेत स्तोत्रं महोत्तमम्। सत्यं सत्यं मयोक्तं ते पार्वती प्राणवल्लभे। गोपनीयं प्रयत्नेन न प्रकाश्यमिदं क्वचित्। इति श्रीभैरवी तन्त्रे शिवपार्वतीः संवादे श्रीमद् उग्रतारा हृदयं श्रीदशमहाविद्या चरण अर्पणम् अस्तु।